श्रीदेव्युवाच भगवान् देवदेवेश सर्वाम्नाय प्रपूजिता सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। भगवानुवाच प्रसादमन्त्रस्य वामदेव ऋषिः पङ्क्तिश्चन्दः सदाशिवो देवता जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनन्तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा हास्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदा पातु षट्त्रिंशान्नस्वरूपधृक् द्राविंशान्नात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्ताण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपस्त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणास्यां तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यं परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक् इद्धं रक्षाकरं देवी कवचं देवदुर्लभम् प्रातःकाले पठेद्यस्तु सोऽभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं कण्ठेयो धारायेदेत कवचं मत्स्वरूपकम् युद्धे च जयमाप्नोति जूते वादे स साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्तास्तस्य देवेशी अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपट्टेन वेष्टितां रजतोदरसंविष्टां कृत्वां वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मी मन्ते मध्येहरूपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमे तन्मनोरमे तव स्नेहं महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदि चेदात्मनो हितं
योर्भयेद्गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीदेव्युवाच भगवान् देवदेवेश सर्वाम्नाय प्रपूजिता सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। गवानुवाच प्रसादमन्त्रस्य वामदेव ऋषिः पङ्क्तिश्चन्दः सदाशिवो देवता जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनन्तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा हास्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदा पातु षट्त्रिंशान्नस्वरूपधृक् द्राविंशान्नात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्ताण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपस्त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणास्यां तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यं परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभम् प्रातःकाले पठेद्यस्तु सोऽभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं कण्ठेयो धारायेदेत कवचं मत्स्वरूपकम् युद्धे च जयमाप्नोति जूते वादे साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्तास्तस्य देवेशी अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपट्टेन वेष्टितां रजतोदरसंविष्टां कृत्वां वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मी मन्ते मद्देहरूपभाक् यस्मै कस्मै न दातव्यं
न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहं महादेवी कथितं कवचं शुभम् न देयं कस्यचिद्भद्रे यदि चेदात्मनो हितं योर्भयेद्गन्धपुष्पाद्यैः कवचं मन्मुखोदितम् तेनार्चिता महादेवी सर्वे देवा न संशयः तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीदेव्युवाच भगवान् देवदेवेश सर्वाम्नाय प्रपूजिता सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। भगवानुवाच प्रसादमन्त्रस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सदाशिवो देवता जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनन्तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा हास्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंशान्नस्वरूपधृक् द्राविंशान्नात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्ताण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपस्त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणास्यां तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यं परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्योजातस्वरूपधृक् इद्धं रक्षाकरं देवी कवचं देवदुर्लभम् प्रातःकाले पठेद्यस्तु सोऽभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवम् कण्ठेयो धारायेदेत कवचं मत्स्वरूपकम् युद्धे च जयमाप्नोति जूते वादे स साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्तास्तस्य देवेशी
अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपट्टेन वेष्टितां रजतोदरसंविष्टां कृत्वां वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मी मन्ते मद्देहरूपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहन् महादेवी कथितं कवचं शुभम् न देयं कस्यचिद्भद्रे यदि चेदात्मनो हितं योर्भयेद्गन्धपुष्पाद्यैः कवचं मन्मुखोदितम् तेनार्चिता महादेवी सर्वे देवा न संशयः तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीदेव्युवाच भगवान् देवदेवेश सर्वाम्नाय प्रपूजिता सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। भगवानुवाच प्रसादमन्त्रस्य वामदेव ऋषिः पङ्क्तिश्चन्दः सदाशिवो देवता जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनन्तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा हास्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंशान्नस्वरूपधृक् द्राविंशान्नात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्ताण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपस्त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणास्यां तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यं परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभम् प्रातःकाले पठेद्यस्तु सोऽभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवम् कण्ठेयो धारायेदेत कवचं मत्स्वरूपकम्
युद्धे च जयमाप्नोति जूते वादे स साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्तास्तस्य देवेशी अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपट्टेन वेष्टितां रजतोदरसंविष्टां कृत्वां वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मी मन्ते मध्येहरूपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहन् महादेवी कथितं कवचं शुभम् न देयं कस्यचिद्भद्रे यदिच्छेदात्मनो हितं योर्भयेद्गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः तेनार्चिता महादेवी सर्वे देवा न संशयः इति भैरवतन्त्रे सदाशिवकवचं सम्पूर्णम्।